येनाक्षरसमां नायमधिगम्य महेश्वरात् कृत्स्नं व्याकरणं तस्मै पाणिनये नमः। वाक्यकारं वररुचिं वाक्यकारं तत्रेदुक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते। स्त्री प्रत्यय प्रकरणे अस्माकं प्रकरणं जातेरस्त्री विषयात् अयोपथात् इति प्रकरणं चलति स्म। तत्र मत्स्यज्ञानम् इति वार्तिकविषये वयं ह्यः चर्चां कृतवन्तः। मत्स्यस्य स्त्री इत्यर्थे मत्स्यस्य ज्ञानम् इत्यत्र मत्स्यस्य स्त्री इत्यर्थे ङीष् प्रत्ययः भवति। मत्स्यस्य ज्ञाम् इति अस्ति। ङीष् ङीपरे मत्स्यस्य यकारस्य लोपः भवति इति उक्तम्। यकारलोपः अत्र विधीयते। अनन्तरं मत्स्यस्य अकारशब्दस्यापि लोपे सति तत्र मत्सी इति रूपं भवति। तद्वयं ह्यः दृष्टवन्तः। तत्र तद्धितावयवत्व अभावात् तत्र विशेषतया वार्तिकं करणीयम् आपतितम्। अन्यथा हलस्तद्धितस्य इति सूत्रेण तत्र लोपः भवितुम् अर्हति स्म। तस्य इति सूत्रेण वयं पूर्वं कृतवन्तः। भवन्तः स्मरति हलस्तस्य इति यथा तत्र मनुषी इत्यत्र यकारलोपः हलस्तद्धितस्य इति सूत्रेण अभवत्। परन्तु अत्र तद्धितविषयः नास्ति इति कृत्वा तत्र एतत् नियमः क्रियते। अत्र कश्चन नियमः क्रियते। अत्र यकारस्य लोपः ङीष् प्रत्यये एव ङीष् प्रत्यये परे एव भवति। तत्र तद्धितप्रत्यये परे तु न भवति इत्यपि तस्य आशयः अस्ति। तत्र किमस्ति? मत्स्यस्य अवयवस्य यकारस्य लोपः स्यात् ञामेव इति नियमार्थम् इदं सूत्रम् इति। अहं पश्य यदा बालमनोरमायाम् अस्मिन् विषये इति नियमार्थम् इदं यकारे परे तु न भवति। तत्र तेन कारणेन तत्र यदा ज्ञाम् इति किम् इति विषयः मात्स्यः अवतारः इति अस्ति। मात्स्यः अवतारः पश्यतु, तत्र यकारलोपः नास्ति। मत्स्यस्य अवतारः मात्स्यः अवतारः इति मत्स्यावतारः इति अस्ति खलु। तत्र तथा एवमस्ति। तर्हि तत्र तु यकारलोपः नास्ति। कारणं किमर्थं? तत्र अण्प्रत्ययान्तः शब्दः सः। तेन कारणेन तत्र मात्स्य इति भवति। तत्र यकारस्य लोपः न भवति इति एतस्य वार्तिकस्य नियमार्थत्वम्। एवं नियमार्थत्वं तत्र इति समन्वयः। तत्र ङीषि तत्र मत्स्यस्य अवयवस्य यकारस्य लोपः स्यात् ञामेव इति नियमार्थम् इदं वार्तिकम् इति नियमः क्रियते। अत्र नियमः क्रियते इति अत्र विषयः। तदेव अहं गतवर्गे अहम् उक्तवान्। तस्मिन् विषये अहं किञ्चित् इतोपि विवरणं करिष्यामि इति। तर्हि तावदेव तत्र वक्तव्यमस्ति। तदुक्त्वा वयम् इदानीम् अग्रे गच्छामः। अग्रिमं सूत्रमस्ति अग्रिमं सूत्रं 519। तत्र सूत्रं पश्यतु। पाककर्ण पर्ण पुष्प फल मूल वाल उत्तरपदाच्च इति तत्र सूत्रमस्ति। एतत् सूत्रम् अत्रापि चकारग्रहणेन ङीष् प्रत्ययः विधीयते। ङीष् प्रत्ययविधायकं सूत्रम्। ङीष् प्रत्ययविधायकं सूत्रमस्ति। किं किमस्ति इति पश्यामः। पाक कर्ण पर्ण पाक कर्ण पर्ण पुष्प फल मूल वाल उत्तरपदाच्च इति
एते शब्दाः यदि उत्तरपदरूपेण भवन्ति तर्हि तत्र यदि एके शब्दाः पाक कर्ण पर्ण पाककर्णपर्णपुष्पफलमूलबालोत्तरपदाच्च पाककर्णपर्णपुष्पफलमूलबालोत्तरपदाच्च अत्र एवमस्ति पाक कर्ण पर्ण पुष्प फल मूल वाल उत्तरपदात् इति अस्ति जातेः इति अनुवर्तते जातिविषयः अस्ति अत्र जातिविषयः अत्र अत्र अस्ति एव तर्हि तत्र पुनः किं किमस्ति ङीष् इति अनुवर्तते ङीष् इति अनुवर्तते अनन्तरम् अनुपसर्जनात् इति एतत् सर्वं तत्र पूर्ववत् यदा पश्यतु अत्र जातेरस्त्रीविषयादयो पदात् इति जातेः इति अनुवर्तते ङीष् इति अन्यतो ङीष् इति ङीष् अनुवर्तते तदनन्तरम् अनुपसर्जनात् इति अधिकारः तत्र अस्ति तर्हि यथा पूर्वं तत्र सर्वं भवति विषयः एवमस्ति तत्र एवमस्ति पाक एते शब्दाः यदि उत्तरपदरूपेण भवन्ति उत्तरपदात् इति यदा पाक तत्र किमस्ति तत्र पाक आदि इत्यादि एवम् उत्तरपदरूपेण भवति यदा ओदनपाकी इत्यादि उदाहरणानि तत्र दत्तवन्तः तत्र पश्यतु ओदनपाकी शङ्कुकर्णी शालपर्णी शङ्खपुष्पी दासीफली दर्भमूली गोवाली इत्यादि इत्यादि शब्दाः तत्र भवन्ति एते सर्वे औषधविशेषाः एतेषां वस्तुतः यौगिकरूपाणि न द्रष्टव्यानि एते सर्वे शब्दाः तत्र औषधविशेषेषु रूढशब्दाः यदा यदि टेक्निकली वयं वक्तुं शक्नुमः ओदनस्य पाकः इव पाकः यस्याः सा तादृशी ओदनपाकी इत्यादिकं वयं वक्तुं शक्नुमः शङ्कुः इव कर्णो यस्याः सा तादृशी परन्तु एतत् सर्वं कस्याश्चित् स्त्रीविशेषस्य विवरणं नास्ति एतत् सर्वं किमस्ति औषधविशेषाः अवयवार्थः न स्वीकरणीयः अत्र इति तस्य आशयः अवयवार्थस्य आवश्यकता नास्ति अवयवार्थस्य महत्त्वं नास्ति कारणं तत् केवलम् एवमेव लिखितमस्ति परन्तु एतत् सर्वं एते सप्तशब्दाः अपि विभिन्न औषधीनां विषये रूढी अस्ति एते सप्तशब्दाः अपि औषधविशेषाः यदा एतस्मिन् विषये ये आयुर्वेदवैद्याः भवन्ति ते अधिकं वक्तुं शक्नुवन्ति मम तु तथा परिज्ञानं नास्ति तत्र एते सर्वे औषधविशेषाः तर्हि एतेषां शब्दानां तत्र किं न करणीयम् अवयवविशेषः न द्रष्टव्यः इति मम कथनं तस्मादेव साक्षात् शब्दानामेव वयं तत्र पश्यामः कथमस्ति इति अवयवानां चिन्तनं करणीयम् इति तु न दृश्यते सो पाक कर्ण पर्ण पुष्प फल मूल वाल उत्तरपदस्य इति अस्ति तेन कारणेन सप्तपदानि अपि सन्ति तत्र ओदनपाकी इति शङ्कुकर्णी तदनन्तरं किमस्ति तत्र दासीफली इति अस्ति तत्र एवमस्ति तदपि एवमपि तद्वद्फलानि तत्र किमपि दित्री काकजङ्घा जिनी इत्यादि औषधविशेषाणां नामानि अपि मम विवरणग्रन्थे दत्तमस्ति न जानामि शङ्खपुष्पी दासीफली इति दर्भमूली इति गोवाली इति गोबालसदृशः बालः यस्याः सा तादृशी इति परन्तु तत्सर्वं एवं तस्य तदेव अहं वदामि तस्य यौगिकार्थः न द्रष्टव्यः यौगिकार्थं पार्श्वे स्थापयामः अस्तु तर्हि एकं शब्दं पश्यामः अत्र सर्वे अकारान्तशब्दाः ओदनपाक इत्यादि भवति तस्मात् पुनः स्त्रीलिङ्गे तत्र एवं भवति ओदनपाकशब्दः ङीष् प्रत्ययः भवति चेत् ओदनपाकी शङ्कुकर्णः शङ्कुकर्णाद् शङ्कुकर्णी शालपर्णशब्दाद् शालपर्णी शङ्खपुष्पशब्दाद् शङ्खपुष्पी इति दासीफलशब्दाद् दासीफली इत्यादि शब्दानाम् औषधिविशेषे रूढा एते
इति अत्र अत्र बालमनोरमायाम् अस्ति, भवन्तः पश्यन्तु। औषधिविशेषे एते प्रसिद्धाः, तस्य आशयः नाम अवयवव्युत्पत्तिरहिता इत्यर्थः। एतेषाम् अवयवव्युत्पत्ति इति अत्र द्रष्टव्यं नास्ति, अवयवव्युत्पत्तिरहिता इति तस्य कथनस्य आशयः बालबोधिन्यां तद् दत्तमस्ति। तर्हि तत्र किं तर्हि स्पष्टम्, इदानीम् अत्र किमपि करणीयं नास्ति, केवलम् एवं किं भवति, ओदनपाक इति शब्दः भवति, ओदनपाकशब्दः भवति। ओदनपाकशब्दात् किं भवति, ङीपु प्रत्ययः भवति। ङीपु प्रत्ययः भवति चेत् यस्य इति च इति अकारलोपे ओदनपाकी इति प्रातिपदिकं भवति, तस्मात् सुप्रत्ययः। तर्हि तत्र सुप्रत्यये तस्य लोपे ओदनपाकी इति तत्र प्रयोगः भवति। एवं भवति, एवं प्रथमा। एवम् अन्ये शब्दाः द्रष्टव्याः। तत्र विशेषतया मया अत्र विवरणं करणीयम् इति तु अहं न पश्यामि। एते शब्दाः द्रष्टव्याः इत्यर्थः। वयम् अग्रे गच्छामः वा? यदि वयं भवन्तः यदि अनुमन्यन्ते अहम् अग्रे गच्छामि। कारणं दर्भमूलशब्दात् ङीपु भवति चेत् दर्भमूली भवति। शङ्कुकर्णशब्दात् शङ्कुपुष्पशब्दात् शङ्कुपुष्पी भवति। दासीफलशब्दात् दासीफली इति भवति। शालपर्णी इत्यत्र शालपर्णशब्दात् शालपर्णी इति भवति। गोपालशब्दात् गोपाली इति। औषधविशेषे रूढायेते इति उक्तं। तावत्पर्यन्तम् एतदुक्त्वा वयम् अग्रिमसूत्रं, तर्हि एतद् इदानीं विवरणम् एतस्य समाप्तं। पाकाद्युत्तरपदात् जातिवाचिनः स्त्रीविषयादपि ङीष् स्यात् इति। तत्र एतस्य सूत्रार्थः एवमस्ति। पागादि उत्तरपदात् जातिवाचिनः स्त्रीविषयादपि ङीष् स्यात् इति अस्ति। ङीष् प्रत्ययः स्यात् इति तस्य आशयः। एते सर्वे शब्दाः औषधिविशेषे रूढायेते इत्यपि उक्तम्। इति एतावत् उक्त्वा वयम् अग्रे गच्छामः। अग्रिमं सूत्रमस्ति इतो मनुष्यजातेः इति अग्रिमं सूत्रम्। इतो मनुष्यजातेः। इतो मनुष्यजातेः इत्यस्य एवमस्ति। इतः मनुष्यजातेः इति द्विपदं सूत्रम्। इतः मनुष्यजातेः इति द्विपदं सूत्रम्। तत्र अनुवृत्ति अस्ति। इतः मनुष्यजातेः ङीष् इति अनुवर्तते। ङीष् इति अनुवर्तते। अत्र ङीष् इति अनुवर्तते। अन्यतो ङीष् इति सूत्रात् ङीष् इत्यस्य अनुवृत्तिः भवति अनुपसर्जनात् इति भवति। तदनन्तरं प्रत्ययः परश्चाद्युदात्तश्च ज्ञाप्रातिपदिकात् स्त्रियाम् अनुपसर्जनात् इति यथा पूर्वं तत्र एतत् सर्वम् एते सर्वे अधिकाराः तत्र भवन्ति। तत्र इतः इत्युक्ते इकारान्तात् इति पञ्चमी। इतः इति इत् तपरकरणमस्ति। ह्रस्व इकारान्तात् इतः इकारान्तात् इत्यर्थः। प्रातिपदिकात् अनन्तरम् इकारान्तात् प्रातिपदिकात् मनुष्यजातिवाचिनः स्त्रियां ङीष् प्रत्ययः भवति इति सूत्रार्थः अस्ति। पश्यतु काशिका। तत्र मनुष्यजातिवाचिनः तदेव इतो मनुष्यजातेः इति उक्तम्। इतो मनुष्यजातेः इति उक्तम्। मनुष्यजातिवाचिनः इति ङीष् प्रत्ययः भवति इत्यर्थः। ङीष् प्रत्ययविधायकं सूत्रम्। ङीष् इदन्त मनुष्यजाति विषयवाची प्रातिपदिकात् स्त्रीत्वविवक्षायां ङीष् प्रत्ययः भवति इति। तस्मात् यदा अदन्त इव इदन्त शब्दानाम् अस्ति, तत्र पूर्वसूत्रेण जातेरस्त्री विषयात् अयोपधात् इति सूत्रे अदन्त शब्दानामेव तत्र उक्तमस्ति। अदन्त शब्दानाम् उक्तं कथम्? अजाद्यदष्टाप् इति सूत्रात् तत्र अतः इति तत्र अनुवृत्ति भवति। कुत्र? जातेरस्त्री विषयात् अयोपधात् इति। अत्र तु तथा नास्ति। अत्र तस्य अनुवृत्तिः नास्ति। तर्हि
पूर्वं जातिवाची उक्तम् अदन्त जातिवाची इति पूर्वसूत्रे प्रतिपादितम् इति तर्हि तत्र इदन्त प्राप्ति न भवति स्म पूर्वं तस्मादेव इदं सूत्रं पुनः आरब्धमस्ति किम् इतः मनुष्यजातेः इति पूर्वसूत्रेण अकारान्त इति अतः इत्यस्य अनुवृत्ति तत्र भवति अजाद्यदष्टापु इति सूत्रात् अत्र अतः इति नास्ति अत्र इतः इति तस्मात् पूर्वसूत्रेण एतत् कार्यं न सम्भवति तस्मादेव नवीनस्य नूतनस्य सूत्रस्य अपरस्य सूत्रस्य आरम्भः प्रातिपदिकादिति तत्रापि विशेषणमस्ति प्रातिपदिकादिति विशेषणमस्ति इतः इति तदन्तविधि भवति तेन कारणेन तर्हि इदन्तात् प्रातिपदिकात् इत्यर्थः भवति तदन्तविधि भवति इतः इत्युक्ते इकारान्तात् इत्यर्थः इतः इत्युक्ते इकारान्तात् प्रातिपदिकात् प्रातिपदिकात् इत्यस्य विशेषणमस्ति इतः इति प्रातिपदिकात् इत्यस्य विशेषणम् इतः इति इकारान्तात् इति विशेषणं तर्हि इकारान्तात् प्रातिपदिकात् अनन्तरं कीदृशप्रातिपदिकं स्यात् तस्य मनुष्यजातिवाचिनः इति उक्तं मनुष्यजातिवाचिनः प्रातिपदिक इति तदपि अस्ति मनुष्यजातिवाचिनः इति विशेषतया तत्र उक्तं मनुष्यजाति भवति तत्र तर्हि इदन्तात् प्रातिपदिकात् अर्थात् इकारान्तात् प्रातिपदिकात् प्रातिपदिकम् इकारान्तं स्यात् मनुष्यवाची शब्दः स्यात् तर्हि तादृश प्रातिपदिकात् स्त्रीत्व विवक्षायां ङीष् प्रत्ययः भवति इति तत्र तस्य उदाहरणं स्त्री ङीष् प्रत्ययः भवति इति उदाहरणं तत्र यदा वयं पश्यामः यदा दक्षः प्रजापतिविशेषः भवति अत्र दक्षः प्रजापतिविशेषः तस्य अपत्यं पश्यतु अत्र एकः विषयः चर्चनीयः अस्ति किञ्चित् मनुष्यजातिविशेषः इति वदति चेत् तत्र किं पश्यामः बालमनोरमायां भवन्तः एकवारं पश्यन्तु बालमनोरमायां किमस्ति दक्षस्य अपत्यं स्त्री इति अस्ति परन्तु दक्षः प्रजापतिविशेषः इत्यपि उक्तमस्ति यदि तत्र किञ्चित् समन्वयः न दृश्यते यदा भवन्तः अपि चिन्तयितुं शक्नुवन्ति दक्षप्रजापति कुत्र मनुष्यः अस्ति दक्षप्रजापति तु देवयोनिविशेषः मनोरमायां तत्र तद् किञ्चित् चिन्तनीयः विषयः मनोरमायाः एतद् विवरणं किञ्चित् तत्र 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 समन्वयः न भवति भवन्तः पश्यन्तु अहं दर्शयामि एकक्षणं कुत्र अस्ति तत् अग्रिमपुटे अस्ति वा इतो मनुष्यजातेः रैट् अत्र पश्यतु इतो मनुष्यजातेः इति अवयवित्पत्तिः इतो शेषपूर्णेन सूत्रं ङीष् स्यात् इति इदन्ताद् मनुष्यजातिवाचिनः स्त्रियां ङीष् स्यात् इत्यर्थः सिद्धान्तकौमुद्यां सूत्रार्थः न दत्तः अस्ति तत्र सिद्धान्तकौमुद्याम् अस्ति वा ङीष् स्यात् इत्येव अस्ति तर्हि तस्य पूर्णविवरणं मनोरमायाम् अस्ति इदन्ताद् मनुष्यजातिवाचिनः स्त्रियां ङीष् स्यात् इत्यर्थः स्त्रीप्रत्ययविधिषु अत इत्यनुवृत्तेः इदन्ताद् जातेरस्त्री विषयादित्य अप्राप्तौ वचनं तदपि अहम् उक्तवान् किमर्थं नवीनं वचनम् आरब्धं नवीनं सूत्रम् आरब्धम् इत्युक्ते जातेरस्त्री विषयादयोपदाद् इति सूत्रेण अत्र कार्यं न भवति इति कृत्वा दक्षस्य अपत्यं स्त्री इत्यर्थे अत इनि अकारलोपः आदिवृद्धि ङीष् यस्येति च इति इकारलोपः गोत्रं च चरणैः सह इति जातिवाचित्वम् इति एतत् सर्वं स्पष्टं तत्र संशयः नास्ति दक्षः इति शब्दः दक्षशब्दात् दक्षस्य अपत्यम् इत्यर्थे इञ् प्रत्ययः भवति चेत् अत इञ् इति भवति तत्सर्वं वयं जानीमः कारणं वयम् अस्माभिः एतत् सर्वं पठितमस्ति मूलशब्दः दक्षशब्दः दक्षस्य अपत्यं स्त्री इत्यर्थे कः प्रत्ययः भवति अन्य प्रत्ययः भवति
अन्यप्रत्ययः भवति इति एतत् अस्माभिः पठितमस्ति तद्धितप्रकरणे। तर्हि क्षम्यताम्, इञ्प्रत्ययः भवति, इञ्प्रत्ययः भवति, इञ्प्रत्ययः भवति चेत् तत्र ञकारस्य लोपः भवति। यस्येति च इति सूत्रेण तत्र दक्षशब्द षकारोत्तर अकारस्य लोपः भवति। अनन्तरं नित् अस्ति इति कृत्वा तद्धिते श्वचामादेः इति नियमानुसारम् अत्र आदिवृद्धिः भवति। रैट्, एतावत् भवन्तः जानन्ति। आदिवृद्धिः भवति चेत् किं भवति? दा इति भवति आदिवृद्धिः। पुनः अयं शब्दः एवं इञ् प्रत्ययः भवति चेत् क्षि इति भवति। तर्हि दाक्षि इति भवति। तस्मात् ङीष् प्रत्ययः अस्ति। एतत् योग्यं दाक्षि इति। तत्र पुनः इञ् प्रत्ययस्य यस्येति च इति सूत्रेण पुनः इकारस्य लोपः भवति। दाक्षि इत्यस्य इकारस्य लोपः भवति। तर्हि किं भवति? दाक्षी इति प्रातिपदिकं भवति। तस्मात् सुप्रत्ययः सुप्रत्यये सति किं तस्य हल्ङ्याभ्यो दीर्घासुदिस्य वृत्तं हल् इति सूत्रेण लोपे तत्र दाक्षी इति तत्र रूपं भवति। एवं दक्षस्य अपत्यम् इत्यर्थे दाक्षी इति प्रयोगः पठितः। परन्तु अत्र प्रजापतिविशेषः इति अर्थः न युज्यते। अत्र सिद्धान्त तत्र लक्ष्मीटीकायां बालमनोरमायां च अयम् अर्थः दत्तः अस्ति। कः अर्थः? एवं एतद् अस्ति। तत्र जातिवाचकत्वं कथं भवति इति सर्वमुक्तं। तत्सर्वमुक्तं प्रजा एतत् चिन्तनीयमस्ति। अत्र विषये चिन्तनीयमस्ति। मनुष्यजातेः इत्यनेन सह प्रजापतिविशेषः इत्युक्ते देवयोनि अस्ति, मनुष्यः नास्ति। प्रजापतिविशेषः दक्षप्रजा। तस्मात् वयम् एवं चिन्तयामः, दाक्षीपुत्रस्य पाणिनेः इति महाभाष्ये यत् प्रयोगः अस्ति, यदा पाणिनि अस्ति खलु, पाणिनेः पितुः नाम दक्षस्य अपत्यम् आसीत्। दाक्षीपुत्रस्य तद् सः दक्षः देवयोनिविशेषः नास्ति, कश्चन मानवः। तथा तस्मात् दाक्षीपुत्रस्य पाणिनेः इसमें दक्षपुरुषस्य उल्लेखः अस्ति। तादृश किमपि तत्र भवितुम् अर्हति, अन्यत् भवितुं नार्हति। तत्र दाक्षीपुत्रस्य पाणिनेः एव दक्षः नाम कश्चन पुरुषः, तस्य अपत्यम् इति दाक्षी इति भवति। अपत्यं स्त्री दाक्षी भवति, तस्याः पुत्रः दाक्षीपुत्रः इति तत्र प्रयोगः अस्ति। पाणिनेः मातुः नाम दाक्षी इति आसीत् इति महाभाष्ये दाक्षीपुत्रस्य पाणिनेः इति प्रयोगः अस्ति। तादृशं किमपि स्यात् अत्र भवितुम् अर्हति, न तु दक्षः प्रजापतिविशेषः इति भवितुं नार्हति। यदि दक्षः प्रजापतिविशेषः इति भवति चेत् इतो मनुष्यजातेः इति सूत्रेण सह तत्र समन्वयार्थं न ज्ञायते। अयं विषयः चिन्त्यः विषयः इति मम कथनस्य आशयः। अग्रे वयं गच्छामः। इतोपि किमस्ति तत्र? तावदेव। तत्र उदमेयस्य अपत्यं स्ति इति औदमेयी इति। अर्थात् यकारः उपधायां यस्य प्रातिपदिकस्य भवति तस्मादपि तत्र किं भवति? ङीष् प्रत्ययः भवति अत्र। अर्थात् तत्र एवं एतत् नास्ति इत्युक्ते अयोपधविषयः अत्र नास्ति। अयोपधविषयः अत्र नास्ति। जातेः इति अनुवृत्तिः अस्ति। यकारोपधशब्दादपि ङीष् भवति इति उदमेयस्य तस्य तत् कथम् अर्थं प्राप्नोति इत्युक्ते अयं विषयः एतदपि एतत् कथम् एवम् अर्थं वयं स्वीकर्तुं शक्नुमः, तस्य कृते किं प्रमाणमस्ति इति एकः प्रश्नः अस्ति। तस्य कृते एवमस्ति ज्ञापकं। पूर्वसूत्रं पश्यतु। जातेरस्त्रीविषयात् अयोपधात् इति पूर्वसूत्रं। तत्र जातेः इति शब्दः अस्ति। जातेः इति शब्दः अनुवर्तमाने सति पुनः इतो मनुष्यजातेः इत्यत्र जातेः इति तत्र पुनः जातेः इति शब्दग्रहणमस्ति। सूत्रेषु अदृष्टं पदं सूत्रान्तरात् अनुवर्तनीयं सर्वत्र इति अस्माकं नियमः। तर्हि पूर्वसूत्रे किमस्ति? पूर्वसूत्रे तु स्पष्टतया जातेः इति शब्दः अस्ति। तर्हि जातेः इति अनुवृत्तिं कर्तुं शक्नुमः वयं। 63 सूत्रसंख्या
तत्र जातेः इति शब्दः अस्ति, तस्य अनुवृत्तिः 64 मध्ये अस्ति एव। तर्हि किमर्थं 65 मध्ये कर्तुं न शक्नोति? तर्हि तद्विहाय आचार्यः स्वयं तत्र 65 सूत्रे जातेः इति शब्दस्य ग्रहणं कृतवान् इति आचार्यः तत्र किमपि रहस्यं स्थापितवान्। अर्थात् किमपि तत्र अस्ति, तदर्थमेव तत्र कृतवान्। तत् किम् इत्युक्ते तत् स्वीकृत्य तत्र योपधादपि इति तत्र ज्ञापकमेतत्। अर्थात् तत्र यकारः येषाम् उपधायां भवति तादृशशब्दानामपि तत्र किं भवति इति। यकारोपधादपि तत्र किं भवति? इकारान्त यकारोपधादपि तत्र स्त्रीत्वविवक्षायां नीष् प्रत्ययः भवति तत्र इति तस्य आशयः। तर्हि तत्र उदमेयस्य अपत्यं स्त्री इति उदमेय शब्दात् तत्र प्रथमम् इञ् प्रत्ययः भवति। उदमेयः, उदमेयः इति कस्यचित् नाम, कस्यचित् नाम अस्ति उदमेयः इति। उदमेय शब्दः तत्र यकारोपधः शब्दः इति तस्य वैशिष्ट्यं ज्ञातं खलु। तत्र उदमेय शब्दस्य उपधायां कः वर्णः अस्ति? यकारः अस्ति। उदमेय शब्दस्य यकारः अस्ति। तर्हि मूल पश्यामः वयं एकक्षणम्। उदमेय कस्य ऋषिविशेषः वा कोऽपि वा भवतु, उदमेय इति एकः। तस्य अपत्यं स्त्री इत्यर्थे अत इञ् इति सूत्रेण इञ् प्रत्ययः, राइट? अत इञ् इति अस्ति। अत इञ् इति ञकारस्य लोपः भवति, ञकारस्य लोपः भवति। तर्हि ञकार इत् भवति चेत् तद्धितेषु अचामादेः इति आदिवृद्धि। तर्हि किं भवति? औ द मे। इदानीं यकारोत्तर अकारस्य लोपः भवति। यकार यस्येति च इति यकारोत्तर अकारस्य लोपः भवति। तेन कारणेन तत्र य इति भवति, य इति भवति, य इति भवति। यकारस्य अकारलोपः जातः। तर्हि इञ् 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 भवति। तर्हि किं भवति? किं प्रातिपदिकं भवति? पश्यतु, तत्र औदमेयि इति प्रातिपदिकं भवति। अस्य वैशिष्ट्यं नाम अत्र अन्तिमवर्णः कः? इकारः। अन्तिमवर्णात् पूर्ववर्णः कः? यकारः। इत्युक्ते अयं शब्दः योपधः अस्ति, यकारोपधः अस्ति। पूर्वसन नियमानुसारं जातेर् अस्त्री विषयात् अयोपधात् इति अस्ति। अत्र सः विषयः नास्ति। अत्र योपधादपि अर्थात् यस्य प्रातिपदिकस्य उपधायां यकारः भवति तस्मात् प्रातिपदिकादपि नीष् प्रत्ययः भवति इति नीष् प्रत्ययः। नीष् प्रत्ययः भवति चेत् पुनः तत्र अकारस्य ईकारस्य लोपे तत्र किं भवति? औदमेयी इति प्रातिपदिकं भवति। औदमेयी इति प्रातिपदिकात् सुप्रत्यये पुनः तत्र सुप्रत्ययस्य अल्ज्ञाभ्यो दीर्घा सुतिस्य पृक्तं हल इति सूत्रेण तत्र किं भवति? तत्र सुप्रत्ययस्य लोपे औदमेयी इति। औदमेयी, औदमेयी अत्र मम मुद्रणदोषः जातः। वस्तुतः ह्रस्वः इकारः भवति। औदमेयी इति ह्रस्वः इकारः भवति खलु, अत इञ् अस्ति। औदमेयी इति अस्ति। सो एतद्रूपं तस्मात् अत्र एकः व्याकरणविशेषः नाम, अत्र किञ्चित् विवरणविशेषः नाम किमस्ति? अत्र एक ज्ञापकता, ज्ञापकम् अस्ति। इदं सूत्रं ज्ञापकमस्ति। किमर्थं? तत्र जातिग्रहणं, जातिग्रहणं तत्र ज्ञापकमस्ति, ज्ञापकम् अस्ति तत्र किञ्चित्। जातिग्रहणम् अर्थात् जातेरस्त्री विषयाद् अयोपधात् इति सूत्रे जातेः इति शब्दः अस्ति। तस्य अनुवृत्तिम् आचार्यः न कृतवान्। न कृत्वा अत्र नवीनतया आचार्यः जातेः इति शब्दस्य प्रयोगं कृतवान्। तेन वस्तुतः वयं जानीमः मात्रोत्सवं मात्रालाभं पुत्रोत्सवं मन्यन्ते वैयाकरणाः। तर्हि एकः शब्दः तत्र विद्यमाने सति, शब्दे विद्यमाने सति पुनः तस्य शब्दस्य प्रयोगः इति गौरवमस्ति। तर्हि तत्र गौरवं
परन्तु आचार्यस्य प्रयोगः सिद्धे सत्य आरम्भः तत्र अस्ति, तत्रापि पूर्वं सिद्धमस्ति, तर्हि पुनः आरब्धमस्ति, तर्हि तत् ज्ञापकम् अर्थः अन्यथा व्यर्थः भवति, व्यर्थं तत् ज्ञापकं भवति इति। अस्तु, तर्हि तत् कार्यम् अभवत्। इदानीं वयम् अग्रे गच्छामः। ज्ञापकं भवद्भिः ज्ञातम्। इदानीं मनुष्यजातेः इति किमर्थम् उक्तम् इति अस्ति। मनुष्य इति किमर्थं? तर्हि तत्र उक्तं तित्तिरिः इति एकम् उदाहरणम् उक्तं। तित्तिरिः इति प्रत्युदाहरणं। तित्तिरिः तित्तिरिः इत्यत्र अन्यलक्षणानि सर्वं भवति। इकारान्तशब्दः, इकारान्तप्रातिपदिकमस्ति, जातिवाचकमस्ति, परन्तु किं नास्ति, तित्तिरि पक्षिविशेषः अस्ति, न तु मनुष्यविशेषः। तेन कारणेन तादृशेभ्यः प्रातिपदिकेभ्यः ङीष् प्रत्ययः न भवेत्, न भवतु इति व्यावृत्तिनिमित्तं सूत्रे तत्र मनुष्यजाते मनुष्यशब्दस्य योगः तत्र तित्तिरि इति अस्ति। पश्यतु, तित्तिरिः पक्षिजातिविशेषः, स्त्रियां ङीष् न, अमनुष्यजातिवाचित्वादिति भावः। तत्र अमनुष्यजातिवाचित्वादिति भावः तत्र एवमस्ति। तत्र तत्र एवमस्ति, जातिवाचित्वा अमनुष्यजातिवाचित्वात् इति, अर्थात् मनुष्यजातिवाचित्वं तत्र नास्ति। तेन कारणेन तत्र ङीष् प्रत्ययः न भवति, ङीष् प्रत्ययः न भवति, तत्र पक्षी अस्ति इति कारणेन तादृशशब्देभ्यः प्रातिपदिकेभ्यः इति न भवतु इति कृत्वा तत्र एतादृश प्रयोगः, तत्र मनुष्यशब्दस्य प्रयोगः कृतः। तत्र कारणं तत्र इदन्तस्त्रीलिङ्गशब्दः अस्ति, सः तित्तिरि इति इदन्तस्त्रीलिङ्गशब्दः। कारणं तत्र पुल्लिङ्गे स्त्रीलिङ्गे च एतेषां शब्दानां प्रयोगः भवति इति अमरकोशादिषु अस्ति एव। तेन कारणेन इदन्तस्त्रीलिङ्गशब्दः एषः, तर्हि तस्य अपत्यम् इत्यर्थे तस्य तत्र एतद् भवितुम् अर्हति। तर्हि तित्तिरि इति शब्दः, तस्मात् तत्र इकारान्तस्त्रीलिङ्गशब्दः अस्ति इति कृत्वा तत्र भवितुम् अर्हति, परन्तु मनुष्यभिन्न अस्ति, पक्षिविशेषः अस्ति इति कृत्वा तत्र तस्य व्यावृत्तिः सूत्रे मनुष्यशब्दस्य प्रयोगः। मनुष्येतर योनिषु एतस्य प्रयोगः न भवति, मनुष्येतर योनिषु अयं न भवेत् इति दर्शयितुम् आचार्यः तत्र मनुष्यशब्दस्य प्रयोगं कृतवान् इति तावदेव। वयम् अग्रे गच्छामः। अग्रिमं सूत्रमस्ति ऊत। ज्ञातं वयं जानीमः, यदा वयम् आरम्भदिनेषु वयं यदा पठितवन्तः तत्र आहत्य 8 स्त्रीप्रत्ययाः सन्ति इति वयं पठितवन्तः। 8 स्त्रीप्रत्ययाः। तत्र तत्र ऊमुतः इति टाप डाप चाप ङीप ङीष ङीन् ऊङ ति इति 8 प्रत्ययाः। तर्हि सामान्यतः सप्तमः प्रत्ययः ऊङ इति अस्ति। तर्हि ऊङ प्रत्ययस्य अत्र विषयः अस्ति। ऊमुतः इति, उतः इति उकारान्तात् इति तदन्तग्रहणं प्रातिपदिकात् इत्यर्थः। उतः इत्युक्ते ऊङ उतः इति द्विपदं सूत्रम्।
ऊङ उतः इति द्विपदं सूत्रं तत्र पश्यतु ऊङ इति प्रथमा एकवचनम् ऊङ प्रत्ययः इति उतः इति पंचमी एकवचनम् उकारान्तात् इति उकारान्तात् इति पंचमी एकवचनं तर्हि ऊङ उतः इति मनुष्यजातेः इति अत्रापि अनुवर्तते पूर्वसूत्रात् मनुष्यजातेः इति अत्र अनुवर्तते अनुपसर्जनात् इति वयं जानीमः तत्तु प्रचलति अग्रे तर्हि प्रत्ययः परश्च आद्युदात्तश्च ज्ञाप्रातिपदिकात् स्त्रियाम् अनुपसर्जनात् एते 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 सर्वे अधिकाराः अनेन सूत्रेण सह तर्हि मनुष्यजातेः काशिकां पश्यामः मनुष्यजातेः इति अनुवर्तते उकारान्तात् मनुष्यजातिवाचिनः प्रातिपदिकात् स्त्रियाम् ऊङ् प्रत्ययः भवति इति अस्ति उकारान्तात् मनुष्यजातिवाचिनः प्रातिपदिकात् स्त्रियाम् ऊङ् प्रत्ययः भवति इति सूत्रार्थः स्पष्टमस्ति स्पष्टता अस्ति उकारान्त प्रातिपदिकं मनुष्यजातिवाची प्रातिपदिकात् स्त्रियां स्त्रीत्व विवक्षायां ऊङ् प्रत्ययः भवति इति तत्र अस्ति मनोरमा काशिकायाः एषा सिद्धान्तकौमुद्याम् उकारान्तात् अयोपधात् मनुष्यजातिवाचिनः स्त्रियाम् ऊङ् स्यात् इति अयोपधात् इत्यत्र इति एतदत्र अपेक्षते इति तदस्ति अत्र तु अर्थे तु तत्र दत्तं नास्ति परन्तु विवरणे तु तत्र दत्तमस्ति अयोपधात् इत्येतदत्र अपेक्षते इति काशिकायाम् अर्थात् अयं विषयः अयोपधविषयः अस्ति तत्र संशयः नास्ति तर्हि अध्वर्योर्ब्राह्मणी इति तत्र उदाहरणानि तत्र दत्तमस्ति अयोपधात् इत्यत्र तत्र एवं तत्र तस्य विवरणमस्ति तर्हि उकारान्तात् अयोपधात् मनुष्यजातिवाचिनः स्त्रियाम् ऊङ् स्यात् इति सूत्रार्थः कस्मात् ऊङ् प्रत्ययः भवति उकारान्तशब्देभ्यः भवति तत्र मनुष्यजातिवाचिनः इत्यपि भवति तर्हि स्त्रियाम् ऊङ् स्यात् इति तत्र शब्दः उदाहरणाय तत्र दत्तमस्ति कुरुः इति शब्दः दत्तः अस्ति कुरुः इति शब्दः तत्र एतस्य उदाहरणरूपेण तत्र दत्तः अस्ति कुरुदेशस्य राजा इत्यर्थे कुरु शब्दः तस्य अपत्यं स्त्री इत्यर्थे कुरुः इति शब्दः निष्पद्यते तत्र हल्ङ्याभ्यो दीर्घासुदिस्य पृक्तं हल इति सूत्रस्य प्रवृत्ति न भवति तस्मादेव सुप्रत्ययस्य ऋत्वविसर्गौ भवतः कारणं हल्ङ्याभ्यो दीर्घाद् इत्यत्र यदि ञन्तः अथवा आपन्दः भवति चेदेव भवति खलु अत्र टाप डाप ञाप चापपि नास्ति ङीप ङीष ङीनपि नास्ति तेन कारणेन हल्ङ्याभ्यो दीर्घासुदिस्य पृक्तं हल इति सूत्रेण तत्र स्त्रीप्रत्ययस्य तत्र लोपः न भवति यदि लोपः न भवति चेत् सुप्रत्ययस्य ऋत्वविसर्गौ भवतः इति स्पष्टं तर्हि तत्र एवमस्ति तत्र एवमपि भवितुमर्हति तत्र कुरुशब्दः तत्र कुरुदेशस्य राजा तस्य अपत्यम् इत्यर्थे तत्र किं भवितुमर्हति तस्यापत्यम् इति सूत्रेण अण्प्रत्ययः अपि भवितुमर्हति अण्प्रत्ययः भवितुमर्हति चेत् टिट्ठाणन् इति सूत्रेण तत्र पुनः ङीष् प्रत्ययः ङीप् प्रत्ययः भवति सत्यं खलु यदि परन्तु तत्र तस्यापत्यम् इति अर्थे तत्र अण्प्रत्ययः नास्ति तत्र वस्तुतः कः प्रत्ययः अस्ति कुरुनादिभ्यो ण्य इति तत्र अस्ति कुरुनादिभ्यो ण्य इति तत्र विशेषसूत्रमस्ति वयं जानीमः वयं पठितवन्तः एतद् अस्माकं तद्धितप्रकरणसन्दर्भे किमस्ति कुर्वादिभ्यो ण्यः एवं ण्यप्रत्ययः अस्ति ण्यप्रत्ययविधायकं सूत्रमस्ति तत्र पश्यतु कुरुनादिभ्यो ण्यः इति सूत्रमस्ति ण्यप्रत्ययम् अस्ति तत्र कुरु अयं क्षत्रियवाजी शब्दः तथा नकारादि क्षत्रियवाजी शब्दाः यदि जनपदस्य नामरूपेण प्रयुज्यन्ते तर्हि तस्यापत्यम् इति तत्र न भवति
तत्र अण् प्रत्ययः भवति इति अर्थः। अस्मिन् अर्थे ण्यप् प्रत्ययः भवति इत्यर्थः। ण्यप् प्रत्ययविधायकं सूत्रमस्ति। कुरुनादिभ्यो ण्यः इति सूत्रं। तत्र ण्यप् प्रत्ययः भवति तस्मिन् अर्थे। ण्यप् प्रत्ययः भवति चेत् तत्र ण्यप् प्रत्ययः भवति। तदनन्तरं किमस्ति तत्र दर्शयामि अहं। तत्र एकं प्रक्रिया दर्शयामि। कः शब्दः मूलशब्दः किं भवति? कुरु इति भवति। तस्मात् कः प्रत्ययः भवति? ण्यप् प्रत्ययः। ण्यप् प्रत्ययः भवति। राइट? ण्यप् प्रत्ययः भवति। ण्यप् प्रत्ययस्य किं भवति इत्युक्ते तत्र वयं पठितवन्तः, भवन्तः स्मरन्ति, एकं सूत्रमस्ति खलु, तत्रैव समीपे अस्ति 41176 तदेव सूत्रमस्ति। किमस्ति? किमस्ति सूत्रं? स्त्रियाम् एतत् सूत्रमस्ति। एतत् सूत्रं पश्यतु। स्त्रियामवन्ति कुन्ति, स्त्रियामवन्ति कुन्ति कुरुभ्यश्च इति नियमः। तत्र अवन्ति कुन्ति कुरु शब्देभ्यः प्रयुक्तः यः तद्राजसंज्ञकः तस्य स्त्रीत्वे विवक्षिते लुक् भवति। अत्र स्त्रीत्वस्य विवक्षा अस्ति। वयं किं रूपं कर्तुं गच्छामः इदानीं? स्त्रीत्वविवक्षायाम् इति विवक्षा अस्माकं किमस्ति? स्त्रीत्वविवक्षा अस्ति। तत्र एवमस्ति, तस्य स्त्रीत्वे विवक्षिते लुक् भवति। अर्थात् किं भवति? लुक् लोपः भवति स्त्रीत्वविवक्षायां। स्त्रीत्वविवक्षा, अत्र स्त्रीत्वविवक्षा अस्ति। वयं तत्र किं वदामः? कुरुदेशस्य राजा कुरुः, तस्य अपत्यं स्त्री इति विवक्षा अस्ति अस्माकं। तर्हि किं भवति? एतेन सूत्रेण, एतत् सूत्रं भवन्तः नोट् कृत्वा स्थापयन्तु। स्त्रियामवन्ति कुन्ति कुरुभ्यश्च इति। स्त्रियामवन्ति कुन्ति कुरुभ्यश्च इति सूत्रेण तत्र दत्तमस्ति। तत्र सिद्धान्तकौमुद्यां अत्र न दृश्यते, परन्तु मुद्रितग्रन्थेषु एतस्य उल्लेखः कृतः अस्ति। कुरुनादिभ्यो ण्यः इति अत्र पश्यतु। अत्र एतत् सूत्रार्थः उक्तः कुरुः इति। तदनन्तरं पश्यतु, एतत् आचार्यः एतयोः द्वयोः सूत्रयोः स्मारणं कृतवान् अस्ति। एतत् अर्थात् कुरुनादिभ्यो ण्यः इति सूत्रेण ण्यप् प्रत्ययः भवति। तदनन्तरं पुनः ण्यप् प्रत्ययः कौरव्यः इति पुल्लिङ्गे रूपं भवति। कौरव्यः इति भवति। कुरोः अपत्यम् इत्यर्थे कौरव्यः इति प्रयोगः भवति पुल्लिङ्गे। स्त्रीलिङ्गे तु कुरुः इति भवति। एवं प्रयोगः भवति। तत्र एनेन स्त्रियामवन्ति कुन्ति कुरुभ्य इति तत्र सूत्रेण तत्र एतस्य लोपः भवति। लोपः भवति चेत्, लुक् लोपः भवति चेत् किं भवति? कुरु इति भवति। तर्हि कुरु शब्दात् अनेन सूत्रेण किं भवति? कः प्रत्ययः भवति? ऊङ् प्रत्ययः भवति। एतत् नवीनम्, इतः पूर्वम् अस्माभिः न कृतमस्ति। ऊङ् प्रत्ययः भवति। ऊङ् प्रत्ययस्य उकारस्य लोपः भवति। उकारस्य लोपः भवति चेत् तत्र किं भवति? उकारस्य लोपः भवति चेत् कुरु ऊ इति भवति। कुरु ऊ इति भवति। अग्रे सवर्णदीर्घः। सवर्णदीर्घे उकारस्य लोपः कथं विधीयते? कस्य लोपः? उकारस्य लोपः कथं विधीयते? उकारस्य लोपस्य अपेक्षा का अस्ति? तदेव सवर्णदीर्घ एव खलु साक्षात्। सवर्णदीर्घ इत्येव अहम् उक्तवान्। तदेव मुद्रणमपि कृतवान्। पश्यतु, अत्र यस्य इति च तु न भवति खलु। तत्र इकारः तु परे नास्ति। अनन्तरं तत्र यस्य इति च इति अकार इकारयोः लोपः भवति। तर्हि अत्र सवर्णदीर्घः भवति। कुरु इति सवर्णदीर्घः भवति। सवर्णदीर्घः भवति, अनन्तरं सुप्रत्ययः भवति। तस्मात् प्रथमा एकवचने। राइट? सुप्रत्ययस्य लोपः न भवति। किमर्थं लोपः न भवति? अत्र एतत् टापन्तविषयः अपि नास्ति, आपन्तविषयः अपि नास्ति, ञन्तविषयः अपि नास्ति। यदि टाप् डाप् चाप् भवति चेत्
सुप्रत्ययस्य लोपः भवति। सो सर्व स्त्रीलिङ्गशब्देभ्यः सर्वदा विसर्गः न भवति इति नास्ति, सर्वदा तथा नास्ति। यथा कुरुः इति शब्दः कुरुः इति ऊरुः इति इत्यादि शब्दाः भवन्ति अग्रे, तत्र सर्वत्र विसर्गः अस्ति। तर्हि अत्र सुप्रत्ययस्य किं भवति, ससजुषो रुः इति सूत्रेण ऋत्वं भवति। ससजुषो रुः इति तत्र ऋत्वं भवति, ऋत्वं भूत्वा पुनः तस्य विसर्गः भवति, तर्हि कुरुः इति भवति। कुरुः इति प्रथमा एकवचनं, तत्र कुरुः इति प्रथमा एकवचनं भवति, ऊङ् प्रत्ययः भवति इति। तत्र ऊङ् प्रत्ययः इति एकस्त्रीलिङ्गस्य विशेषं विशिष्टं रूपम् एतत्, एतद् वयं प्रथमवारं दृष्टवन्तः, रैट्। अग्रे गच्छामः। तदनन्तरं पुनः तत्र किमस्ति इत्यादौ तत्र लुक् इति अयोपधात् इति किमर्थम् इति एक दलप्रयोजनं तत्र उक्तमस्ति। तत्र दलप्रयोजनमस्ति यकारोपध भिन्नं, तत्र किमर्थम् इति अयोपधात् यकारोपध भिन्नम् इति किमर्थं, तस्य उत्तरम् उक्तं। प्रत्युदाहरणम् अध्वर्युशब्दः, अध्वर्यु इति शब्दः तत्र प्रत्युदाहरणम् अस्ति, पश्यतु। अयोपधादध्वर्युः इति अध्वर्युः इति, अध्वर्युः इति तत्र न भवति। किमर्थम्, अध्वर्यु इति तत्र किमस्ति, अध्वर्युशाखा अध्यायिनी इति अर्थे भवितुम् अर्हति। तत्र अध्वर्युः इति यः कापि अध्वर्युशाखां पठति इति तस्मिन् अर्थे अध्वर्युशाखा अध्यायिनी परकः शब्दः एषः, अथवा अध्वर्यु शाखाध्यायी वंशोद्भवा इत्यर्थे भी भवितुमर्हति। उभयदापि कर्तुं शक्यते। यः कापि अध्वर्यु किं भवति, शाखा अध्ययनं करोति या सा भवितुमर्हति, तद् न भवितुमर्हति इति नास्ति। तस्य कृते अहं यमस्मृति परह्यः उक्तवान्, पुरा नारीणां मौञ्जः इति आसीत् इति अहम् उक्तवान्। तथा कथं भवति इति प्रश्नः न उद्भवति इदानीं, कारणं गतदिवसे अहं तस्मिन् विषये अहं विवरणं दत्तवान्। यमस्मृत्यादिषु तत्र स्त्रीणामपि तत्र किमस्ति, इदानीमपि आर्यसमाजादिषु स्त्रीणाम् उपनयनं कुर्वन्ति, इदानीमपि अस्ति, तत् पुरातनकाले एव आसीत् इति नास्ति। इदानीमपि आर्यसमाजीयाः याः महिलाः भवन्ति तासां मौञ्जीबन्धनं भवति, तेषाम् उपनयनम् अस्ति, उपनयनसंस्कारः इदानीमपि अस्ति। पुराकल्पे तु नारीणां मौञ्जीबन्धनमिष्यते इति अहं पूर्वम् उक्तवान् आसम्। तर्हि तत्र एतत् अर्थः अन्यथा शाखा अध्यायी वंशोद्भवा इत्यपि भवितुं शक्यते। यत्र शाखाध्ययनं चलति तस्मिन् वंशे जाता इत्यर्थे शाखाध्ययन वंशोद्भवपरा इत्यपि तत्र भवितुम् अर्हति। अस्तु नाम एनिवे, परन्तु अत्र शब्दस्य वैशिष्ट्यं नाम अत्र किमस्ति, एतस्य शब्दस्य किमस्ति, तत्र एकैकं पश्यामः। आ अनन्तरं किमस्ति, ध अस्ति, अनन्तरं किमस्ति, व अस्ति, अध्वा एवमस्ति, ऋ अस्ति, अनन्तरं य अस्ति, अनन्तरम् उ अस्ति इति अध्वर्यु इति शब्दः। अध्वर्यु इति शब्दः अत्र किमस्ति, अत्र वैशिष्ट्यं नाम अन्तिमवर्णः उकारः, तस्मात् पूर्ववर्णः यकारः, इत्युक्ते योपथः। यकारः उपधायाम् अस्ति, यकारः उपधायाम् अस्ति, तर्हि तत्र योपथ प्रतिषेधः अस्ति अनेन सूत्रेण। अयोपथात् इति अस्ति, अयोपथात् इति अनेन व्यावृत्तिः। तत्र किं भवति, अत्र ऊङ् प्रत्ययः न भवति, अत्र ऊङ् प्रत्ययः न भवति, एतस्मात् सुप्रत्ययः भवति, तस्य पुनः विसर्गः भवति। अध्वर्युः इति रूपं भवति, अध्वर्युः इति रूपं तत्र दत्तमस्ति, तत्र अध्वर्युः इत्येव भवति, तत्र एव भवति, अध्वर्युः इति भवति, रैट्। एतावदेव तत्र प्रत्युदाहरणविषये प्रतिपादनीयमस्ति। अग्रे गच्छामः। अप्राणिजातेश्च इति एकवार्तिकमस्ति, वयं पश्यामः। तत्र
अप्राणिजातेश्चारज्वादीनाम् इति तत्र दृश्यते। तत्र किं किम् अस्ति इति वयं पश्यामः। तत्र अप्राणिजातेः च अरज्वादीनाम् उपसंख्यानम् इति वार्तिकम्। अप्राणिजातेः च अरज्वादीनाम् उपसंख्यानम् इति। रज्वादि पर्युदासाद् उवर्णान्तेभ्यः एव, तत्र उवर्णान्तेभ्यः एव, तत्र पर्युदासः रज्जु आदि त्यक्त्वा इति अस्ति खलु। तस्मात् किं करणीयम्? उवर्णान्तादेव इति, तस्मादेव तत् त्यक्तव्यम् इति उक्तं खलु। अन्यान्तानां चेत् रज्ज्वादीनां किमर्थं त्यागः करणीयः, पर्युदासः किमर्थं योजनीयः? तर्हि रज्ज्वादिपर्युदासाद् उवर्णान्तेभ्य एव इति तत्र वार्तिकस्य पश्यतु। अत्र अत्र उभयत्रापि किञ्चित् अप्राणिजातेषु इति अस्ति। तर्हि पश्यतु, रज्ज्वादि भिन्नानाम् अप्राणिजातिवाचकानामपि नीष् उपसंख्यानम् इत्यर्थः। रज्ज्वादि भिन्नानां, रज्जु आदि अन्येपि केचन शब्दाः सन्ति। तत्र रज्ज्वादि भिन्नानाम् अप्राणिजातिवाचकानाम् अपि ऊङ् उपसंख्यानम् इति तत्र आशयः। रज्ज्वादि पर्युदासादि अकार तत्र केवलम् उकार विषयः एव भवति, अन्यत्र तु अतिप्रसङ्गः न भवति इति तत्र एवमस्ति। रज्ज्वादि सदृशानां वर्णान्तानामेव ग्रहणं भवति। अत्र रज्ज्वादि सदृशानां वर्णान्तानामेव ग्रहणं भवति। अत्र तत्र कश्चन न्यायः अस्ति। ननिव युक्तमन्यसदृशाधिकरणे तथा हि अर्थगतिः इति एकः न्यायः अस्ति। तस्मादेव तत्र रज्ज्वादिसदृशानां वर्णान्तानामेव ग्रहणादिति भवति। तत्र उकारान्त वर्णान्तानामेव भवति। तत्र रज्ज्वादि इति उक्तमस्ति। रज्ज्वादि इति तत्र किं करणीयमस्ति? रज्ज्वादि इति तत्र तर्हि वार्तिकस्य अर्थः अरज्ज्वादीनाम् अप्राणिजातेः च ऊङः उपसंख्यानं रज्ज्वादि भिन्न इति अस्ति। रज्ज्वादि भिन्न इत्यस्य तत्र एवम् अर्थः स्वीकर्तव्यः। तत्र एवं भवति, रज्ज्वादि अर्थेभ्यः तु न भवति, रज्ज्वादि शब्देभ्यः इति भवति। रज्ज्वादि अर्थेभ्यः तु न भवति, रज्ज्वादि शब्देभ्यः तत्र एवं भवति इति। तर्हि उकारान्त रज्जु इत्यादि भिन्न अर्थात रज्जु आदि शब्दान् त्यक्त्वा प्राणिभिन्न जातिवाचक उकारान्त शब्देभ्यः स्त्रीलिंगे ऊङ् स्त्रीत्वविवक्षायाम् ऊङ् प्रत्ययः स्यात् इति तस्य वार्तिकस्य अर्थः। नञ्पर्युदासः अस्ति। नञ्पर्युदासः अस्ति कारण नञ् इव एतयोः युक्त अन्यसदृशाधिकरणे तदा हि अर्थगतिः इति अस्ति। नञ् यत्र भवति इव अत्र भवति, तत्र नञ् युक्त इव युक्त पदस्य किं भवति? तद्भिन्न तत्सदृश अधिकरणमस्ति, आश्रयः अस्ति, तस्य बोधकं भवति इति तस्य नियमः। नञ् इव युक्तम् अन्यसदृशाधिकरणे तथा हि अर्थगतिः इति न्यायेन तत्र किं ज्ञातव्यं? रज्ज्वादिसदृशानां वर्णान्तानाम् इति ग्रहणं करणीयम् इति अस्ति। तत्र कश्चन न्यायः अस्ति तत्र। तर्हि तद्भिन्न तत्सदृश अधिकरणम् इति तत्र। तर्हि एवं रज्ज्वादि इत्यस्य सत्सदृश उवर्णान्तशब्दात् इति तस्य आशयः। तत्सदृश उवर्णान्तशब्दात् इति रज्ज्वादिसदृशानाम् उवर्णान्तानामेव तत्र रज्जुं त्यक्त्वा रज्ज्वादिसदृशानाम् उवर्णान्तानाम् इत्युक्ते तत्र वर्णान्तत्वं दर्शयति। तत्र रज्जुशब्दं त्यक्त्वा तत्सदृशानाम् उवर्णान्तानां ग्रहणम् इति आचार्यस्य एक प्रयोगवैशिष्ट्यम् एतत्।
एकं प्रयोगवैशिष्ट्यमस्ति तत्र रज्ज्वादि सदृशानाम् इति अरज्ज्व इति उक्तं खलु तर्हि रज्जुशब्दं त्यक्त्वा अन्येषां शब्दानां परन्तु रज्जुशब्दं त्यक्त्वा तद्भिन्न तत्सदृश रज्जु भिन्न रज्जु सदृश तर्हि कथं तद्भवति रज्जु भिन्न इति रज्जु शब्दं पार्श्वे स्थापयामः तत्सदृश इत्युक्ते तस्य उकारत्वं स्वीकुर्मः उकारान्तत्वं स्वीकुर्मः तादृश उकारान्त शब्दाः इति तदेव तद्भिन्नत्वे सति तत्सदृशत्वम् इति तस्य आशयः अहम् उक्तवान् खलु तत्र यदा तत्सदृशाधिकरणे तथा हि अर्थगतिः इति तस्य आशयः एवमस्ति तद्भिन्न तत्सदृश यदधिकरणं भवति तस्मात् इत्यर्थः रज्जु इति तत्सदृशं नाम उकारान्तत्वं तद्भिन्नं नाम रज्जु त्यक्त्वा अन्येषां शब्दानाम् इति अर्थः तत्र प्राणिवाचकानाम् अप्राणिवाचकानाम् इत्यर्थः स्पष्टम् अभवत् इति मन्ये तर्हि एकं रहस्यम् आचार्यः तथा तत्र स्थापितवान् प्रत्यक्षं वक्तुं शक्नोति स्म परन्तु न कृतवान् तद् एक रज्जुशब्दस्य त्यागः अपि व्यावृत्तिरपि अत्र अभवत् उकारग्रहणमपि अत्र अभवत् मात्रालाभम् उत्तरोत्सवं मन्यन्ते वैयाकरणाः तर्हि पुनः एकशब्दस्य प्रयोगस्य आवश्यकता नास्ति तद् आचार्यः एवं कृतवान् इति आशयः तस्य सो स्पष्टमस्ति उदाहरणाय तत्र एवमस्ति किम् उदाहरणं दत्तमस्ति तत्र रज्ज्वादिपर्युदासादुवर्णान्तेभ्य एव अलाब्ध्वा कर्कन्ध्वा इति तृतीया एकवचनस्य रूपं दत्तमस्ति तृतीया एकवचनमस्ति वस्तुतः अलाबूः कर्कन्धूः इति अस्ति अलाबूः अनयोः दीर्घान्तत्वेपि नोङ् धातोः इति विभक्त्युदात्तत्वप्रतिषेध ऊङः फलम् इति तत्रापि स्वरविशेषः अत्र भवति कारणं एतौ द्वौ शब्दौ अपि वस्तुतः एतौ शब्दौ दीर्घ अस्ति एव पश्यतु अलाबु इति शब्दः अस्ति अलाबु वीणा यदा अलाबु शब्दः अस्ति खलु अलाबु इति अस्ति तत्र किमस्ति तत्र एतस्य विवरणं दत्तमस्ति एकक्षणम् अलाबूटा इति अलाब्वा इति तत्र उदाहरणं दत्तमस्ति एतौ द्वौ अपि शब्दौ उ प्रत्ययान्तौ तर्हि तत्र अन्दोदात्तः पुनः ऊङ् अनन्तरं सवर्णदीर्घः यदा भवति अलाबू इति शब्दः अलाबू इति प्रातिपदिकम् अलाबू इति प्रातिपदिकस्य कः अर्थः अलाबू इत्युक्ते लौकी तत्र एतदस्ति खलु अलाबुवीणा निर्घोष इति कुत्र पाणिनीयशिक्षायाम् अलाबु शब्दस्य प्रयोगः अस्ति अलाबुवीणा निर्घोष इति अनुस्वारस्य अनुनासिकस्य वा उच्चारणसन्दर्भविषये तत्र अलाबुवीणा इति प्रयोगः अस्ति अनन्तरं कर्कन्धु इति शकन्धु कर्कन्धु इत्यादि उदाहरणानि भवन्तः सन्धिप्रकरणे पठितवन्तः इति मन्ये कर्कन्धु इति शब्दः तत्र अस्ति कर्कन्धु इत्युक्ते भवन्तः किं वदति बेर् इति वदति खलु तदस्ति कर्कन्धु इति कर्कन्धु इत्युक्ते तद्फलं यदा भवन्तः खादन्ति तत् कृष्णवर्णस्य तद् अलाबु इति लौकी कर्कन्धु इति बेर् इति तद्भवति अलाबु तर्हि तत्र किं भवति तत्र उ प्रत्ययान्तः अनन्तरम् उदात्त उ तत्र भवति तर्हि अलाबू आ इति कृत्वा तत्र अलाब्वा इति अस्ति अलाबु ऊङ् प्रत्ययः भवति चेत् सवर्णदीर्घे तत्र अलाबू इत्येव भवति तत्र टा प्रत्ययः भवति तृतीया एकवचने टा इति प्रत्ययः भवति टा प्रत्ययस्य टकारस्य लोपे आ भवति अलाबु आ भवति चेत् तस्य उदात्तत्वं भवति एकक्षणं टेक्स्ट् मध्ये
नोङ् धात्वोः इति विभक्त्युदात्तत्वप्रतिषेध ऊङः फलम् इति दत्तमस्ति। वस्तुतः यदा एतस्य सूत्रस्यापि किञ्चित् विवरणं कर्तव्यमस्ति अस्मिन् सन्दर्भे इति कृत्वा वयमेवं कुर्मः। इदानीं तस्य कृते किञ्चित् समयः अपेक्षितः भवति। अनन्तरं तस्मादहम् इदानीम् अत्र स्थगयामि। एतस्य सूत्रस्य नोङ् धात्वो इति सूत्रस्य विवरणेन सह अहं श्वः करिष्यामि। अत्र बहु वृष्टिः, अहं किमपि श्रोतुमेव न शक्नोमि। इदानीम् अहम् अत्र स्थगयामि। वयम् एतस्य विवरणेन सह श्वः अस्माकं वर्गस्य आरम्भः। शान्तिमन्त्रेण आरम्भं कुर्मः। सर्वे भवन्तु सुखिनः, सर्वे सन्तु निरामयाः, सर्वे भद्राणि पश्यन्तु, मा कश्चित् दुःखभाग् भवेत्। ॐ शान्ति शान्ति शान्तिः। धन्यवादः। धन्यवाद। धन्यवाद।